वै सत्रम् सत्रमासद आसदर्धिपरिमितम् ऋद्धिपरिमितं यशस्कामाः ऋद्धिपरिमितमित्यृद्धिपरिमितम् यशस्कामास्तेषाम् यशस्कामा इति यशः कामाः तेषां सोमम् सोमगं राजानं राजानं यशः यश आर्च्छत् आर्च्छत्सः स गिरिं गिरिमुद उदयेत् अयेतं तमग्निः अग्निरनो अनोद उदयेत् अयेतौ तामग्निशोमौ अग्निशोमौ सम् अग्निशोमाविद्यग्नि सोमौ समभवताम् अभवतां तौ ताविन्द्रः इन्द्रो यज्ञविभ्रष्टः यज्ञविभ्रष्टो नो यज्ञविभ्रष्ट इति यज्ञविभ्रष्टः अनुपरा परेत् अयेतौ तावब्रवीत् अब्रवीत् याजयतं मा मेति इति तस्मै तस्मा एतामिष्टिम् इष्टिन्निः निरवपदाम् अवपदामाग्नेयम् आग्नेयमष्टाकपालम् अष्टाकपालमेन्द्रम् अष्टाकपालमित्यष्टाकपालम् ऐन्द्रमेकादशकपालम् एकादशकपालकं सौम्यम् एकादशकपालमित्येकादशकपालम् सौम्यं चरन् चरन्दयाः तयैव एवास्मिन् अस्मिन् तेजः तेज इन्द्रियम् इन्द्रियं ब्रह्मवर्चसम् ब्रह्मवर्चसमधत्ता ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अधत्तायः यो यज्ञविभ्रष्टः यज्ञविभ्रष्टः स्यात् यज्ञविभ्रष्ट इति यज्ञविभ्रष्टः स्यात् तस्मै तस्मा एतामिष्टिम् इष्टिन्निः निर्वपेत् वपेदाग्नेयम् आग्नेयमष्टाकपालम् अष्टाकपालमैन्द्रम् अष्टाकपालमित्यष्टाकपालम् ऐन्द्रमेकादशकपालम् एकादशकपालकं सौम्यम् एकादशकपालमित्येकादशकपालम् सौम्यं चरन् चरण्यते यदा ज्ञेयः आज्ञेयो भवति भवति तेजः तेज एवास्मिन् अस्मिन् तेन दधाति दधाति यद् यदैन्द्रः ऐन्द्रो भवति भवतीन्द्रियम् इन्द्रियमेव एवास्मिन् अस्मिन् तेन दधाति दधाति यद् यत्सौम्यः सौम्यो ब्रह्मवर्चसम् ब्रह्मवर्चसं तेन ब्रह्मवर्चसमिति ब्रह्म
ब्रह्म वर्चसम् तेनाग्नेयस्य आग्नेयस्य च सौम्यस्य च चैन्द्रे ऐन्द्रे समाश्लेषयेत् तेजः समाश्लेषयेत् आश्लेषयेत् तेजश्च चैव अस्मिन् ब्रह्मवर्चसं च ब्रह्मवर्चसमिति ब्रह्म वर्चसं च समीची दधाति समीची दधात्यग्निशोमीयम् अग्निशोमीयमेकादशकपालम् अग्निशोमीयमित्यग्निशोमीयम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् वपेद्यम् यं कामः कामो नोपनमेत् उपनमेदाग्नेयः उपनमेदित्युपनमेत् आग्नेयो वै ब्राह्मणः सः स सोमं पिबति स्वामेव एव देवतास्वेन भागधेयेनेति भागधेयेन उपधावति सैव एनं कामेन समर्थयति उपैनम् एनं कामः कामो नमत्यग्निशोमीयम् अग्निशोमीयमष्टाकपालम् अग्निशोमीयमित्यग्निशोमीयम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् ब्रह्मवर्चसकामः ब्रह्मवर्चसकामोऽग्निशोमौ ब्रह्मवर्चसकामयति ब्रह्मवर्चसकामः अग्निशोमवेव अग्निशोमवित्यग्निशोमौ एव स्वेन भागधेयेनेति भागधेयेन उपधावति तौ तावेव अस्मिन् ब्रह्मवर्चसं धत्तः ब्रह्मवर्चसमिति ब्रह्म वर्चसं धत्तो ब्रह्मवर्चस्येव ब्रह्मवर्चसेति ब्रह्म वर्चसी एव भवति यदष्टाकपालः अष्टाकपालस्तेन अष्टाकपाल इत्यष्टाकपालः तेनाग्नेयः आग्नेयो यच्छ्यामागः श्यामागस्तेन सौम्यः समृद्धै सोमाय समृद्ध्या
शक्लैव्याद् विधीयात् विधीयाद्रेतः रेतो हि वै वा एतस्मात् वाजिनमपक्रामति अपक्रामत्यथा अपक्रामतीत्यपक्रामति अथैषः एष क्लैव्याद् विभाय सोममेव वाजिनग्स्वेन भागधेयेनेति भागधेयेन उपधावति सः स एवास्मिन् रेतः रेतो वाजिनं दधाति न क्लीवः क्लीवो भवति ब्राह्मणस्पत्यमिति ब्राह्मणः पत्यम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेद् ग्रामो ब्रह्मणः ग्रामगाम इति ग्रामगामः ब्रह्मणस्पतिम् पतिमेव स्वेन भागधेयेनेति भागधेयेन उपधावति सः स एवास्मै सजातानिति सजातानि प्रयच्छति ग्राम्येव भवति गणपति याज्यानुवाक्ये गणपति इति गणपति याज्यानुवाक्ये भवतः याज्यानुवाक्ये इति याज्यानुवाक्ये भवतः सजातैरेव सजातैरिति सजातैः एवैनं गणवन्तं करोति गणवन्तमिति गणवन्तं करोत्येतामेव निर्वपेद्यः यः कामयेत ब्रह्मन् विषं नाशयेयमिति मारुति याज्यानुवाक्ये याज्यानुवाक्ये कुर्यात् याज्यानुवाक्ये इति याज्यानुवाक्ये कुर्यात् ब्रह्मण्येव विषं नाशयति अर्यम्णे चरुन्निः निर्वपेत् सुवर्गकामोऽसौ सुवर्गकाम इति सुवर्गकामः असौ वै वा आदित्यो अर्यमणमेव एव स्वे
अर्यम्णे अर्यम्णे चरुण्णिः निर्वपेद भवेद्यः यः कामयेत कामयेत दानकामाः दानकामा मे दानकामा इति दानकामाः मे प्रजाः प्रजाः स्युः प्रजा इति प्रजाः स्युरिति इत्यसौ असौ वै वा आदित्यः आदित्यो अर्यमायः यः खलु वै ददाति ददाति सः सोऽर्यमा अर्यमार्यमणम् अर्यमणमेव एव स्वेन स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवास्मै अस्मै दानकामाः दानकामाः प्रजाः दानकामा इति दानकामाः प्रजाः करोति प्रजा इति प्रजाः करोति दानकामाः दानकामाः अस्मै दानकामा इति दानकामाः अस्मै प्रजाः प्रजा भवन्ति प्रजा इति प्रजाः भवन्त्यर्यम्णे अर्यम्णे चरुण्णिः निर्वपेद वपेद्यः यः कामयेत कामयेत स्वस्ति स्वस्ति जनतामियामिति इत्यसौ असौ वै वा आदित्यः आदित्यो अर्यमार्यमणम् अर्यमणमेव एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवैनम् एनं तद्गमयति गमयति यत्र यत्र जिगमिषति जिगमिषतीन्द्रः इन्द्रो वै देवानामानुजावरः आनुजावर आसीत् आनुजावर इत्यानुजावरः आसीत् सः स प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत्तस्मै ऐन्द्रमानुषूकम् आनुषूकमेकादशकपालम् आनुषूकमित्यानुषूकम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निरवपत् अवपत्तेन तेनैव एवैनम् एनमग्रम् अग्रम् देवतानाम् पर्यणयत् अनयत् बुद्धवती अग्रवती अग्रवती याज्ञानुवाक्ये अग्रवती याज्ञानुवाक्ये अकरोत् याज्ञानुवाक्ये याज्ञा अनुवाक्ये अकरोत् बुद्ध्रादेव
एनमग्रम् अग्रम् परि पर्यणयत् अनयद्यः यो राजन्यः राजन्य आनुजावरः आनुजावरः स्यात् आनुजावर इत्यानुजावरः स्यात् तस्मै तस्मादेदम् ऐन्द्रमानुषोगम् आनुषोगमेकादशकपालम् आनुषोगमित्यानुषोगम् एकादशकपालग्निः एकादशकपालमित्येकादशकपालम् निर्भवेदिन्द्रम् इन्द्रमेव एव स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनमग्रम् अग्रगम् समानानां परिणयति नयति बुद्धवती अग्रवती बुद्धवती इति बुद्धवती अग्रवती याज्ञानुवाक्ये अग्रवती इत्यग्रवती याज्ञानुवाक्ये भवतः याज्ञानुवाक्ये इति याज्ञानुवाक्ये भवतो बुद्ध्यादेव एनमग्रम् अग्रम् परिणयति नयत्यानुषोगः आनुषोगो भवति आनुषोग इत्यानुषोगः भवत्येष एषा हि एतस्य देवतायः य आनुजावरः समृद्ध्यै आनुजावर इत्यानुजावरः समृद्ध्यैः समृद्ध्या इति समृद्ध्यै यो ब्राह्मणः आनुजावरः आनुजावरः स्यात् आनुजावर इत्यानुजावरः स्यात् तस्मादेदम् बार्हस्पत्यमानुषोगम् आनुषोगम् आनुषोगमित्यानुषोगम् चरुन्निः निर्वपेत् वपेत् बृहस्पतिमेव एव स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनमग्रम् अग्रगम् समानानां परिणयति नयति बुद्धवती अग्रवती बुद्धवती अग्रवती याज्ञानुवाक्ये अग्रवती याज्ञानुवाक्ये भवतः याज्ञानुवाक्ये याज्ञानुवाक्ये भवतो बुद्ध्यादेव एनमग्रम् अग्रम् परिणयति नयत्यानुषोगः आनुषोगो भवति आनुषोग इत्यानुषोगः भवत्येष एषा हि एतस्य देवतायः आनुजावरः समृद्ध्यै आनुजावर इत्यानुजावर
त्रयस्त्रिगुंशद्दुहितरः त्रयस्त्रिगुंशदिति त्रयः त्रिगुंशत् दुहितर आसन् आसन्ताः ताः सोमाय राज्ञे ददात् अददात्तासाः तासागुं रोहिणीमुपैद ऐताः ता ईष्यन्ते पुनः अगच्छन्ताः तानो अन्वयेत ऐताः ताः अयाचताः अस्मै न पुनः पुनरददात् अददात् सः सोऽब्रवीत् ऋतममीश्व यथा समावच्छ उपैष्यामि समावच्छ इति समावदेशः उपैष्याम्यथा उपैष्यामीत्युपैष्यामि अथ ते पुनर्दास्यामीति सः स ऋतमामीत् आमीताः ता अस्मै पुनरददात् तासागुं रोहिणीमेव उपैद ऐतं तैयक्ष्मः आच्छद्राजानं राजानैयक्ष्मः आरदिति तद्राजयक्ष्मस्य जन्म राजयक्ष्मस्येति राजयक्ष्मस्य जन्म यत्पापीयान् अभवत् तत्पापयक्ष्मस्य यत् पापयक्ष्मस्येति पापयक्ष्मस्य जायाभ्यो विन्दत् अविन्दत्तत् तज्जायेन्यस्य यः एवमेतेषां यक्ष्माणां जन्म वेदना नैनमेते यक्ष्मा विन्दन्ति सः स एताः एव नमस्यन्नुपाधावत् अधावत्ताः ता अब्रुवन् वरं वृणामहै समावच्छ एव समावच्छ इति समावदेशः एव नः न उपायः आय इति तस्मादेतमादित्यं चरन्निः निरवपन् अवपन्नेन तेनैव एनं पापात् अमुञ्चन् यः पापयक्ष्मगृहीतः स्यात् पापयक्ष्मगृहीत इति पापयक्ष्मगृहीतः स्यात् कस्मै एतमादित्यं चरन्निः
अहमेव एव स्वेन स्वेन भागधेयेन भागधेयेनोपभागधेयेनेति भागधेयेन उपधावति धावति ते एवैनं पापात् सामान् मुञ्चन्ति अमावास्यायान्निः अमावास्यायामित्यमावास्यायां निर्वपेदमुमेव आप्यायमानमित्याप्यायमानम् अन्वा आप्याययति प्याययति नवो नवो भवति नवो नव इति नवः भवति जायमान इति पुरोऽनुभाग्या भवति पुरोऽनुभाग्येति पुरः अनुभाग्या भवत्यायुः आयुरेव अस्मिन् तया दधाति आदित्या आप्याययन्तीति इति याज्या एनमेतया प्याययति कान्ताय कल्याणनिधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः Oh